संस्कृत भाषा शिक्षण में आपका स्वागत है। पूर्व पाठ में हमने इतः पूर्वम, इतः परम इन शब्दों का अर्थ जान लिया है। इस पाठ में पहले हम उन शब्दों की पुनरावृत्ति करेंगे, फिर कुछ विरुद्धार्थक शब्दों के बारे में जानकारी प्राप्त करेंगे। नमो नमः। सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयम् इतः पूर्वम् इतः परम् अनयोः अर्थं ज्ञातवन्तः। तस्य अधिकम् अभ्यासम् इदानीं कुर्मः। यथा अहम् इतः पूर्वं प्राध्यापकः आसम्, इतः परं मन्त्री भविष्यामि। अत्र एकः अभ्यासः अस्ति। अनयोः साहाय्येन वयम् अभ्यासं कुर्मः। उदाहरणार्थं गोविन्दः इतः पूर्वं निरुद्योगी आसीत्, इतः परम् उद्योगी भविष्यति। कृपया वदन्तु। गोविन्दः इतः पूर्वं निरुद्योगी आसीत्, इतः परम् उद्योगी भविष्यति। नारायणः इतः पूर्वं ब्रह्मचारी आसीत्, इतः परं गृहस्थः भविष्यति। रमाकान्तः इतः पूर्वं कर्मचारी आसीत्, इतः परं सेवानिवृत्तः भविष्यति। रामः इतः पूर्वं गायकः आसीत्, इतः परम् अभिनेता भविष्यति। चिदानन्दः इतः पूर्वम् अस्वस्थः आसीत्, इतः परं स्वस्थः भविष्यति। उत्तमम्। इदानीं भवन्तः इतः पूर्वम् इतः परम् अनयोः आधारेण वाक्यानि रचयन्तु। अहम् इतः पूर्वं शिशुः आसम्। उत्तमम्। अहम् इतः परं वैद्यः भविष्यामि। उत्तमम्। अहम् इतः परं क्रीडापटुः भविष्यामि। शोभनम्। अहम् इतः परं तन्त्रज्ञः भविष्यामि। उत्तमम्। अहम् इतः परं सैनिकः भविष्यामि। देशसेवामपि करिष्यति खलु? भवती वदतु। अहम् इतः परं विज्ञानिनी भविष्यामि। उत्तमम्। अहम् इतः परं नर्तकी भविष्यामि। उत्तमम्। अहम् इतः परं शिक्षिका भविष्यामि। सुन्दरम्। अहम् इतः परं वैद्या भविष्यामि। उत्तमम्। अहम् इतः परं गायिका भविष्यामि। उत्तमम्। अहम् इतः परं नटी भविष्यामि। सुन्दरम्। अहम् इतः परं तन्त्रज्ञा भविष्यामि। शोभनम्। अहम् इतः परं समाजसेविका भविष्यामि। पूर्वतनपाठे वयं रिक्तं पूर्णम् एतयोः अर्थं ज्ञातवन्तः। इदानीं तस्य अधिकम् अभ्यासं कुर्मः। यथा चषकः रिक्तः अस्ति। वदन्तु। चषकः रिक्तः अस्ति। उत्तमम्। कूपी पूर्णा अस्ति। कूपी पूर्णा अस्ति। पुनःपूरणी रिक्ता अस्ति। रिक्ता अस्ति। उत्तमम्। कागदं रिक्तम् अस्ति। अत्र एकः अभ्यासः अस्ति। एतेषां शब्दानाम् आधारेण वयम् एकम् अभ्यासं कुर्मः। यथा कागदं रिक्तम् अस्ति। भवती वदतु। पुस्तकं रिक्तम् अस्ति। उत्तमम्। प्रकोष्ठः रिक्तः अस्ति। उत्तमम्। गर्तः रिक्तः अस्ति। उत्तमम्।
कपाटिका पूर्णा अस्ति। समीचीनम्। भवनं रिक्तम् अस्ति। पत्रं रिक्तम् अस्ति। उत्तमम्। स्थालिका रिक्ता अस्ति। उत्तमम्। पात्रं रिक्तम् अस्ति। उत्तमम्। नदी पूर्णा अस्ति। उत्तमम्। उद्यानं पूर्णम् अस्ति। हा, आम्रवृक्षः पूर्णः अस्ति। उत्तमम्। सरोवरं पूर्णम् अस्ति। उत्तमम्। स्यूतः पूर्णः अस्ति। समीचीनम्। वृक्षः पूर्णः अस्ति। उत्तमम्। मन्दिरं रिक्तम् अस्ति। उत्तमम्। क्रीडाङ्गणं पूर्णम् अस्ति। उत्तमम्। पेटिका पूर्णा अस्ति। उत्तमम्। नगरं पूर्णम् अस्ति। उत्तमम्। नदी पूर्णा अस्ति। उत्तमम्। कोशः, कोशस्य अन्तः लेखनी अस्ति। कोशस्य अन्तः लेखनी अस्ति। कोशात् बहिः लेखनीं स्वीकरोमि। पेटिका, पेटिकायाः अन्तः गन्धवर्तिका अस्ति। पेटिकायाः अन्तः गन्धवर्तिका अस्ति। गन्धवर्तिकां बहिः स्थापयामि। पेटिका, पेटिकायाः अन्तः किमस्ति इति पश्यामः वा? पेटिकायाः अन्तः किमस्ति? पेटिकायाः अन्तः पुस्तकम् अस्ति। पेटिकायाः अन्तः किमस्ति? पेटिकायाः अन्तः धनम् अस्ति। पेटिकायाः अन्तः आभरणम् अस्ति। आभरणम्। पेटिकायाः अन्तः किमपि नास्ति। अन्या कापि वदति वा? पेटिकायाः अन्तः किमस्ति? पेटिकायाः अन्तः वायुः अस्ति। पश्यामः। अहमेव पेटिकायाः अन्तः किमस्ति इति पश्यामि। भवन्तः जागरूकाः भवन्तु। ओ, पेटिकायाः अन्तः अन्या काचित् पेटिका अस्ति। पश्यामः। ओ, सुन्दरी पेटिका। अस्याः अन्तः किमस्ति? पश्यामः वा? धैर्येण पश्यामः। पेटिकायाः अन्तः कुञ्चिका अस्ति। पेटिकायाः अन्तः कुञ्चिका अस्ति। अहो, बहिः कोऽपि शब्दं करोति। विशाला, कः आगतवान्? पश्यतु। आचार्य, बहिः कोऽपि नास्ति। अस्तु, आगच्छतु। इदानीं बहिः अन्तः अनयोः एकम् अभ्यासं कुर्मः। अत्र एकस्य गृहस्य चित्रम् अस्ति। गृहस्य अन्तः किमस्ति, गृहात् बहिः किमस्ति इति क्रमशः एकैकं वाक्यं वदतु। भवती वदतु। गृहस्य अन्तः महिला अस्ति। उत्तमम्। गृहात् बहिः कुक्कुरः अस्ति। उत्तमम्। गृहस्य अन्तः चित्रम् अस्ति। उत्तमम्। गृहात् बहिः धेनुः अस्ति। उत्तमम्। गृहात् बहिः नारिकेलवृक्षः अस्ति। समीचीनम्। गृहस्य अन्तः मार्जालः अस्ति। उत्तमम्। गृहात् बहिः सोपानम् अस्ति। भवन्तः इदानीं भवतां गृहस्य अन्तः किमस्ति, बहिः किमस्ति इति वाक्यानि वदन्ति वा? मम गृहात् बहिः आम्रवृक्षः अस्ति। उत्तमम्। मम गृहात् बहिः क्रीडाङ्गणम् अस्ति। समीचीनम्।
मम गृहस्य अन्तः पीठम् अस्ति। मम गृहस्य अन्तः सङ्गणकम् अस्ति। मम गृहस्य अन्तः दूरदर्शनम् अस्ति। समीरः वाक्यं वदतु। मम गृहस्य अन्ते पाकशाला अस्ति। गृहस्य अन्तः पाकशाला अस्ति। उत्तमम्। मम गृहात् बहिः तृणानि सन्ति। मम गृहस्य अन्तः देवमन्दिरम् अस्ति। मम गृहस्य अन्तः स्नानगृहम् अस्ति। समीचीनम्। मम गृहात् बहिः मृगालयः अस्ति। मम गृहात् बहिः मार्गः अस्ति। मम गृहस्य अन्तः दूरवाणी अस्ति। अधुना एकम् अभ्यासं कुर्मः। लालकृष्णस्य गृहम् अस्ति। तस्य गृहस्य अन्तः किमस्ति, बहिः किमस्ति इति अत्र लिखितमस्ति। एतस्य आधारेण वयं वाक्यानि वदामः। उदाहरणार्थं गृहस्य अन्तः उत्पीठिका अस्ति। गृहात् बहिः आम्रवृक्षः अस्ति। वदन्तु। गृहस्य अन्तः उत्पीठिका अस्ति। गृहात् बहिः आम्रवृक्षः अस्ति। गृहस्य अन्तः अतिथिप्रकोष्ठः अस्ति। गृहात् बहिः उद्यानम् अस्ति। पूजास्थानं कार्यानम्। गृहस्य अन्तः पूजास्थानम् अस्ति। गृहात् बहिः कार्यानम् अस्ति। स्नानगृहं शुनकः। गृहस्य अन्तः स्नानगृहम् अस्ति। गृहात् बहिः शुनकः अस्ति। शयनप्रकोष्ठः शौचालयः। गृहस्य अन्तः शयनप्रकोष्ठः अस्ति। गृहात् बहिः शौचालयः अस्ति। आसन्दः नारिकेलवृक्षः। गृहस्य अन्तः आसन्दः अस्ति। गृहात् बहिः नारिकेलवृक्षः अस्ति। कपाटिका क्रीडाङ्गणम्। गृहस्य अन्तः कपाटिका अस्ति। गृहात् बहिः क्रीडाङ्गणम् अस्ति। दूरदर्शनं गोशाला। गृहस्य अन्तः दूरदर्शनम् अस्ति। गृहात् बहिः गोशाला अस्ति। भित्तिघटी कूपः। गृहस्य अन्तः भित्तिघटी अस्ति। गृहात् बहिः कूपः अस्ति। पाकशाला मार्गः। गृहस्य अन्तः पाकशाला अस्ति। गृहात् बहिः मार्गः अस्ति। उत्तमं। बहु सम्यक् अभ्यासं कृतवन्तः। अंतः बहिः ये दोनों अव्यय है। अंतः का अर्थ है अंदर तथा बहिः का अर्थ बाहर। अंतः अव्यय का प्रयोग करने से पहले षष्ठी विभक्ति का प्रयोग किया जाना चाहिए। जैसे गृहस्य अन्तः प्रकोष्ठः अस्ति। मम गृहस्य अन्तः सङ्गणकम् अस्ति। मम गृहस्य अन्तः सङ्गणकम् अस्ति। मम गृहस्य अन्तः दूरदर्शनम् अस्ति। गृहस्य अन्तः महिला अस्ति। जब हम बहिः का प्रयोग करते हैं उससे पहले पंचमी विभक्ति का प्रयोग करना चाहिए। जैसे गृहात् बहिः उद्यानम् अस्ति। मम गृहात् बहिः आम्रवृक्षः अस्ति। मम गृहात् बहिः क्रीडाङ्गणम् अस्ति। मम गृहात् बहिः तृणानि सन्ति। मम गृहात् बहिः मृगालयः अस्ति। मम गृहात् बहिः मार्गः अस्ति। अब आप यहाँ कई दृश्य देखेंगे जहाँ
अंतः बहिः का प्रयोग किया गया है। अन्तः कः अस्ति? अन्तः कोऽपि अस्ति वा? अहो, सर्वे बहिः गतवन्तः इति चिन्तयामि। अस्तु, आवां गच्छावः। अस्तु। अन्तः कः अस्ति? अन्तः कोऽपि अस्ति वा? हरि ओम्, सम्पादकमहोदय अस्ति वा? नास्ति, सः बहिः गतवान् अस्ति। एवं वा? भवतु, अहं पुनः दूरवाणीं करोमि। धन्यवादः। नास्ति, सः बहिः गतवान् अस्ति। विजय कुमार सिंह अस्ति वा? आम्, अन्तः अस्ति। धन्यवादः। आम्, अन्तः अस्ति। आम्, अन्तः अस्ति। बुद्धिर्बलं यशोधैर्यम् निर्भयत्वं मनोहिता आचार्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। आचार्य, अन्तः आगच्छामि वा? आगच्छतु। यदि पुनः विलम्बेन आगच्छति तर्हि अन्तः न प्रवेशयामि। अन्तः न प्रवेशयामि। अन्तः न प्रवेशयामि। वयम् इदानीम् एकं सुभाषितं शृण्मः। पुस्तकस्थातु या विद्या, पुस्तकस्थातु या विद्या, परहस्तगतं धनम्, कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्, कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्, पुस्तकस्थातु या विद्या, पुस्तकस्थातु या विद्या, परहस्तगतं धनम्, कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्, कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। सुभाषितस्य अर्थः एवमस्ति। बह्व्यः विद्याः पुस्तकेषु भवन्ति एव, वयं जानीमः, परन्तु विद्या सर्वदा बुद्धौ भवेत्। यथा विद्या बुद्धौ भवेत् तथैव धनम् अपि स्वसमीपे तिष्ठेत् भवेत्।
अन्यस्य अपरस्य समीपे भवति तर्हि किं प्रयोजनं? कार्यकालः यदा आगच्छति आवश्यकतायां सत्यां विद्या धनम् उभयमपि अस्माकम् उपयोगाय भवेत्। या विद्या यत् धनं समये उपयोगाय न भवति तत् द्वयमपि अस्ति चेदपि निष्प्रयोजनमेव। महाभारते दानशूरः कर्णः सर्वाः अपि विद्याः जानाति स्म। यदा युद्धकालः समुत्पन्नः रणरङ्गे कापि विद्या तस्य सहायकरी न जाता। पुस्तकों में लिखी हुई विद्या, दूसरों को दिया हुआ धन उस समय हमारा कोई काम नहीं आते जब हमको उनकी आवश्यकता होती है। अर्थात जो विद्या मस्तिष्क में हो और जो धन अपने पास हो, आवश्यकता पड़ने पर वही ज्ञान और धन हमारे काम आते हैं। अहम् इदानीम् एकां कथां श्रावयामि। पुरा भारद्वाजः इति कश्चन महर्षिः आसीत्। तस्य आश्रमे भारतवर्षस्य अनेकेभ्यः स्थानेभ्यः आगताः छात्राः पठन्ति स्म। सः सर्वान् समानरीत्या पश्यति स्म। प्रीत्या प्रेम्णा विद्यायाः दानं करोति स्म। भारद्वाजः वृद्धः सञ्जातः। एकदा ब्रह्मा भारद्वाजस्य आश्रमं प्रति आगतवान्। ब्रह्मा पृष्टवान्, भोः महर्षे, भवान् अस्मिन् वयसि अपि छात्रान् पाठयन् अस्ति। भवतः आयुः समाप्तमस्ति। भवतः क्रियाशीलतां दृष्ट्वा तुष्टोऽस्मि अहं। भवते पुनः 100 वर्षाणाम् आयुः यौवनञ्च भवते ददामि। ब्रह्मणः वचनं श्रुत्वा आश्रमवासिनः सर्वेपि सन्तुष्टाः। अनेकेभ्यः प्रदेशेभ्यः पुनः छात्राः भारद्वाजस्य आश्रमं प्रति आगताः। सर्वान् छात्रान् भारद्वाजः श्रद्धया पाठितवान्। आश्रमे उपनिषत् विषये शास्त्रादिविषये चर्चा समुत्पन्ना। एवमेव 100 वर्षाणि अतीतानि। पुनः कदाचित् ब्रह्मा आश्रमम् आगतवान्। तेजस्वी भारद्वाजः तं नमस्कृतवान्। ब्रह्मा पृष्टवान्, भोः महर्षे, भवते अहं 100 वर्षाणि आयुः दत्तवान्। भवान् तस्य सदुपयोगं कथं कृतवान्? तदा भारद्वाजः वदति, अध्ययनम् अध्यापनञ्च मया कृतं। बहवः शिष्याः मया पाठिताः। ब्रह्मा तस्य वाक्यं श्रुत्वा पुनः पृच्छति, भवते पुनः 100 वर्षाणाम् आयुः ददामि चेत् भवान् किं करिष्यति? तदा भारद्वाजः वदति, पुनः अध्ययनम् अध्यापनञ्च करिष्यामि इति। ब्रह्मा पृच्छति, किं भवते पत्नीपुत्रादयः नावश्यकाः? किं भवान् सुखं न अभिलषति? तदा भारद्वाजः वदति, भोः भगवन्, शिष्याः एव मम पुत्राः। वेदपरम्परा एव मम सुखं। वेदपरम्परायाः संरक्षणाय पुनः अपि अहं 100 वर्षाणि यापयामि। तत्रैव मम सुखं, मम आनन्दः, मम सन्तोषः अस्ति। तदा ब्रह्मा महात्मन् कीर्तिमान् भवतु इति आशिषा अनुगृह्य प्रतिगतवान्। अहो, भारद्वाजस्य अनुकरणीया निस्पृहता। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसके साथ ही इस पाठ की समाप्ति होती है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।